ओम एनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धूतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानदं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तम प्रवरम मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः इष्ट्युपसंख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ उत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टपरिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं प्रातिपदिकसंज्ञाम् उपयुज्य यद्यत् कार्यं प्रवर्तते तेषु ह्रस्वस्य विधानम् आरब्धं वर्तते। गोस्त्रियोरुपसर्जनस्य इति तस्यैव अनुवर्तनं क्रियते, तस्य ह्रस्वविधानस्यैव अनुवर्तनं क्रियते गोस्त्रियोः उपसर्जनस्य इति। पूर्वतनं सूत्रं किमासीत्? ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रं। नपुंसकलिङ्गे विद्यमानस्य प्रातिपदिकस्य ह्रस्वः विधीयते, ह्रस्वो भवति इति अजन्तस्य नपुंसकलिङ्गे विद्यमानस्य प्रातिपदिकस्य अन्त्यस्य स्थाने ह्रस्वः भवति इति सूत्रार्थः तत्र दृष्टः। इदानीम् अनपुंसके विद्यमानस्य नपुंसकेतरस्य गोशब्दस्य स्त्री इत्युक्ते अत्र स्त्रीशब्दः न, अपि तु स्त्रीप्रत्ययः। स्त्रीप्रत्ययः कुत्र वर्तते? स्त्रीप्रत्ययानां विधानं कुत्र क्रियते? चतुर्थाध्याये प्रथमपादे मध्ये अपि तृतीयाध्यायस्य तृतीयपादे अपि स्त्रियाम् इत्युक्त्वा स्त्रियां क्तिन् स्त्रियां क्तिन् थागा पापचो भावे तत्र नपुंसके भावे क्तः इति सूत्रात् पूर्वं मध्ये स्त्रीप्रत्ययानां विधानं वर्तते। कृत् अधिकारे अपि कृत्प्रत्ययाधिकारे अपि स्त्रीप्रत्ययानां विधानम् अस्ति। एवमेव तत्र तद्धितात् पूर्वं तद्धितप्रत्ययविधानात् पूर्वम् एकं प्रकरणं स्त्रियम् अधिकृत्य कृतम्, अधिस्त्री एकं प्रकरणं तत्रापि वर्तते, अत्रापि इदम् एकं प्रकरणं वर्तते। स्त्रीशब्देन अत्र स्त्रीप्रत्ययः ग्राह्यः। स्त्रीप्रत्ययान्तस्य शब्दस्य उपसर्जनस्य किं भवति? ह्रस्वो भवति इति तस्यैव अनुवर्तनं, ह्रस्वविधानम् अनुवर्तते। पदच्छेदं पश्यामः। गोस्त्रियोः इति एकं पदम्, उपसर्जनस्य इति अपरं पदम्। गोस्त्रियोः इति षष्ठीविभक्त्यन्तस्य द्विवचनान्तस्य रूपम्, उपसर्जनस्य इति षष्ठीविभक्त्यन्तस्य प्रथमा एकवचनस्य रूपम् इति। अनुवृत्तिः किं? यथा उक्तं ह्रस्वविधानम् अनुवर्तते इति, अतः प्रातिपदिकस्य इति वर्तते, ह्रस्वः इत्यपि वर्तते। गोस्त्रियोः उपसर्जनस्य प्रातिपदिकस्य ह्रस्वः इति सूत्राक्षराणाम् अथवा सूत्राक्षरैः सूत्रार्थः वर्णितव्यः, वर्णनीयः। एवं पश्यामः। गो इति स्वरूपग्रहणं, गो इति शब्दस्य स्वरूपं ग्रहणीयं। स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रमस्ति खलु, तत्सूत्रबलात् अत्र गोशब्देन गो इति पदेन गो इति स्वरूपः ग्राह्यः, स्वरूपं ग्राह्यं, क्षम्यता, स्वरूपस्य ग्रहणं कर्तव्यम्। अग्रे स्त्री इत्यत्रापि तथैव वा इति चेत्, स्त्री इत्यस्य स्वरूपग्रहणं न, अपि तु अत्र प्रत्ययग्रहणं। कथं ज्ञायते अत्र प्रत्ययग्रहणं कर्तव्यं न स्वरूपस्य इति चेत्, अत्र स्वरितत्वात् इति उच्यते। स्वरितेन किं कृतं भवति अस्मिन् शास्त्रे? स्वरितत्वं यत्र यत्र भवति तत्र कः अर्थः गृह्यते? स्वरितेनाधिकारः इति, एवं वा?
स्वरितत्वयुक्तं शब्दरूपं अधिकृतं वेदितव्यम् इति यत्र यत्र स्वरितग्रहणं भवति तत्र तस्य अधिकारः अस्ति इति ज्ञायते। अधिकारः अस्ति इति न ततः परं तत् प्रकरणम् आरब्धम् इति तु वयम् एतावत् प्रतिदिनं जानीमः, परन्तु अत्र विशेषं बोधयति किमिति इति चेत् यत्र यत्र स्वरितत्वं भवति तत्र तत्र अधिकृतार्थस्य ग्रहणमिव कर्तव्यम्। इत्युक्ते अत्र अधिकारः इति न, अन्यत्र अधिकारः वर्तते खलु, तस्य ग्रहणम् अत्र कर्तव्यम् इत्यपि, अन्यत्र अधिकारः विहितः, अधिकारः अन्यत्र अस्ति। चतुर्थाध्यायस्य प्रथमपादे अस्ति तस्य अधिकारः, स्त्रीप्रत्ययस्य अधिकारः। तदधिकार उक्तानां स्त्रीप्रत्ययानाम् अत्र ग्रहणं कर्तव्यम् इति अत्र स्वरितत्वं क्रियते, पश्यामः कथमिति। उम्रूपं शब्दस्य इति उभयोः स्वरूपग्रहणे प्राप्ते वृत्तिकारः वचनं वक्ति, गोशब्देन अत्र स्वरूपग्रहणं कर्तव्यं, स्त्री इति पदेन तावत् प्रत्यग्रहणं कर्तव्यम् इति। कथमिदमुभयं साध्यम् इति चेत् गोस्त्रियोः इत्यत्र स्त्रीशब्दः स्वरितः प्रतिज्ञायते, इत्युक्ते तत्र स्वरितः अस्ति इति मन्तव्यम्। स्वरितेन किं भवति? स्वरितेन अधिकारस्य अवगतिर्भवति। स्वरितेन अधिकारः इति सूत्रमस्ति, तत्सूत्रं तत्र तत्सूत्रार्थं मनसि निधाय यत्र यत्र स्वरितविधानमस्ति तत्र तस्य अधिकारः भवति इति वेदितव्यम् इति। तेन स्त्रियामित्यधिकृत्य ये प्रत्ययाः विहिताः अटापादयः तेषां ग्रहणं भवति, न तु स्त्र्यर्थाभिधायिनां शब्दानां ग्रहणम् इति। स्त्रीप्रत्ययेन स्त्र्यर्थः इति न ग्रहणीयः, तस्य स्त्र्यर्थस्य ग्रहणं न कर्तव्यम्, अपि तु स्त्रीप्रत्ययाधिकारोक्तानां प्रत्ययानां ग्रहणं कर्तव्यम् इति। अवगतं वा? एवं च गोशब्देन स्वरूपस्य, इत्युक्ते उपसर्जनस्य गोशब्दस्य उपसर्जनस्य स्त्रीप्रत्ययस्य किं भवति? ह्रस्वो भवति इति सूत्रार्थः, एवं वा? उपसर्जनस्य गोस्त्रयोः उपसर्जनस्य, उपसर्जनस्य इति प्रत्येकस्य विशेषणं, प्रत्येकं विशनष्टि, गोशब्दमपि विशनष्टि। उपसर्जनस्य गोशब्दस्य उपसर्जनस्य स्त्रीप्रत्ययान्तस्य इति। तिन्नादीनां तु ह्रस्वभावित्वाभावात् अग्रहणम् इति उच्यते। यतोहि स्त्री इति अधिकारः, त्र्यधिकारस्तावत् चतुर्थाध्याये प्रथमपादे अपि अस्ति, यथा पूर्वमुक्तं तृतीयाध्यायस्य तृतीयपादे अपि स्त्रियां क्तिन् इति कृत्वा तत्र अधिकारः स्त्री इत्यस्य अस्ति। तथापि अत्र कृतधिकारे विहितस्य क्तिन्नादीनां प्रत्ययानां ह्रस्वभावी किमपि नास्ति, ह्रस्वभावीवर्णः कोऽपि नास्ति, अतः ह्रस्वभावित्व अभावात् अग्रहणं, तस्य अत्र ग्रहणं न भवति। तापादयस्तावत् दीर्घान्ताः विधीयन्ते, तेषां ह्रस्वविधाने तात्पर्यमस्ति इति कारणेन तेषामेव ग्रहणम् इति। तिन्नादीनां ह्रस्वभावित्वाभावात् अग्रहणम् इति उच्यते। अस्तु, इदानीम् उपसर्जनग्रहणं तयोः विशेषणं, तयोः कयोः? गोस्त्रियोः विशेषणं। गोरुपसर्जनस्य स्त्रीप्रत्ययान्तस्य उपसर्जनस्य इति। अत्र अन्यदेकं पदं षष्ठ्यन्तम् अनुवर्तते, किं? प्रातिपदिकस्य इति, एवं वा? ह्रस्वोनुपुंसके प्रातिपदिकस्य उपसर्जनस्य गोस्त्रियोः ह्रस्वः, एतत् सर्वम् अत्र अस्ति। उपसर्जनस्य इति गोशब्दस्य स्त्रीप्रत्ययान्तस्य विशेषणं कृतं, तेन उपसर्जनस्य गो इति शब्दस्य उपसर्जनस्य स्त्रीप्रत्ययान्तस्य इत्यर्थः ग्राह्यते। तदनन्तरं पुनः प्रातिपदिकस्य इत्यपि तत्र योजनीयम्। उपसर्जनस्य गोशब्दान्तस्य प्रातिपदिकस्य इत्यर्थः करणीयः। उपसर्जनस्य स्त्रीप्रत्ययान्तान्तस्य प्रातिपदिकस्य इति अर्थः करणीयः। तदन्तविधिः अत्रापि पुनः भवति, पश्यामः। अत्र प्रतिपदोक्तस्य प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यस्य ग्रहणं नास्ति। अत्र कुत्र उपसर्जनस्य इति अस्ति खलु, अत्र गोस्तर्योरुपसर्जनस्य इत्यत्र उपसर्जनपदेन कस्य ग्रहणं कर्तव्यम् इति चेत् प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यस्य न, अपि च
गौणार्थकस्य लोके उपसर्जनशब्दस्य गौणार्थः इति गौणार्थे उपसर्जनम् इति पदम् उपयुज्यते। इदम् उपसर्जनं नाम गौणम् इति तस्य ग्रहणं कर्तव्यम् इति। वस्तुतः अग्रे अग्रे प्रत्युदाहरणेषु एतदुभयं ग्राह्यम् इति उच्यते। प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यस्यापि ग्रहणं कर्तव्यं, गौणार्थकस्य लौकिकस्य उपसर्जनशब्दस्यापि ग्रहणं कर्तव्यम् इति अग्रे तत् स्फुटीभवति। अत्र तावत् उपसर्जनपदेन अत्र गौणार्थः स्वीक्रियते। इदानीम् एकः प्रश्नः आयाति किमिति इति चेत्, भिन्नवचनान्तत्वात् कथं विशेषणम् इति। विशेषणं किमुक्तम्? उपसर्जनम् इति तयोः विशेषणम् इत्युक्तम्। विशेषणं विशेष्यं कुत्र भवति? विशेष्यविशेषणभावसम्बन्धः कुत्र स्थाप्यते? यत्र विभक्त्यन्तं समानं भवति, एवं वा? रामः शूरः। रामः प्रथमाविभक्त्यन्तो प्रथमान्तः एकवचनान्तः, राम इति शब्दः। वीरः शूरः इत्यपि यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि इति नियमः। अत्र तु तथा नास्ति खलु? यल्लिङ्गं यद्वचनम्, अत्र लिङ्गमस्ति अथवा विभक्तिरस्ति, परन्तु वचनं तु भिन्नं भिन्नम् अस्ति, एवं वा? गोस्त्रयोः इति द्विवचनान्तम्, उपसर्जनस्य इति एकवचनान्तम्। द्विवचनान्तस्य एकवचनान्तेन सह कथं विशेषविशेषणभावसम्बन्धः इति, भिन्नवचनान्तत्वात् कथं विशेषणम् इति प्रश्नः। गोस्त्रयोः इति, उपसर्जनम् इति, अनयोर्मध्ये भिन्नविभक्त्यन्तमस्ति। एतौ तावत् भिन्नविभक्त्यन्तौ शब्दौ, अतः अनयोर्मध्ये कथं विशेषविशेषणभावः इति प्रश्नः कृतः। उच्यते उपसर्जनम् इति प्रत्येकं सम्बन्धात्। उपसर्जनम् इति शब्दं यदस्ति, इति पदम् यदस्ति, तत् प्रत्येकमपि सम्बध्यते गोशब्देन सह, त्रिप्रत्ययान्तेन सह, अतः द्विवचनं न सम्बध्यते। अत्र तावत् समुदायस्य गोस्त्रिजोः इति समुदायस्य उपसर्जनमिति विशेषणं नास्ति, अपि तु तदवयवभूतानां गोशब्दस्य उपसर्जनमिति विशेषणं, स्त्री इति शब्दस्यापि उपसर्जनमिति तस्य विशेषणम्। अवगम्यते वा? गोस्त्रियोः इति समुदायस्य उपसर्जनम् इति विशेषणम् इति चेत् भवतां प्रश्नः समीचीनः, परन्तु गो अन्यत् स्त्री, अनयोः प्रत्येकं प्रत्येकमपि सम्बध्यते उपसर्जनमिति पदम्। गोशब्देन सह उपसर्जनमिति शब्दः सम्बध्यते, स्त्रीशब्देनापि सह उपसर्जनमिति पदं सम्बध्यते, अतः प्रत्येकसम्बन्धात् द्विवचनं न सम्भवति। अतः वृत्तिकारः पृथक् पृथक् निरूपयति गोरुपसर्जनस्य, स्त्रीप्रत्ययान्तस्य उपसर्जनस्य इति। प्रत्येकस्य विशेषणमस्ति इति द्योतयितुम् अत्र पृथक् उपसर्जनस्य उपसर्जनस्य इति योजयति, नो चेत् गोस्त्रिजोः उपसर्जनस्य इत्येव उदेत्। अवगतं वा? स्पष्टं महोदय। उपसर्जनस्य गोशब्दस्य उपसर्जनस्त्रीप्रत्ययस्य च किं भवति? ह्रस्वो भवति इति उच्यते खलु? गोस्त्रयोरुपसर्जनस्य उपसर्जनान्तस्य गो इति शब्दस्य किं भवति? ह्रस्वो भवति। एवम् उपसर्जनस्त्रीप्रत्ययान्तस्य किं भवति? ह्रस्वो भवति इति उच्यते। इदानीं गोकुलं राजकुमारीपुत्रः इति अस्ति प्रयोगः। इदानीं गोकुलम् इत्यत्र गोशब्दस्य उपसर्जनसंज्ञा अस्ति वा? उपसर्जनत्वमस्ति वा गोकुलम्? अस्ति।
उपसर्जनम उपसर्जनम यत गो इति पदम तस्य ह्रस्वो भवति इति वक्तव्यं खलु अत्र गुकुलम इति स्यात् खलु अत्र ह्रस्व प्राप्तिः अस्ति एवमेव राज्ञः कुमारी इति राजकुमारी राजकुमार्याः पुत्रः इति राजकुमारी पुत्रः इति अस्ति इदानीं राजकुमारी इति पूर्वपदं पुत्रः इति उत्तरपदं राजकुमारी इत्यस्य उपसर्जनम् इति संज्ञा अस्ति वा अस्ति अस्ति उपसर्जनान्तस्य स्त्रीप्रत्ययस्य किं भवति अथवा ह्रस्वः स्यात् इत्युक्ते राजकुमारीपुत्रः इति स्यात् प्रयोगः इष्यते राजकुमारीपुत्रः इति गोस्त्रियोरुपसर्जनस्य इति सूत्रेण अत्रापि गोकुलम् इत्यत्र राजकुमारीपुत्रः इत्यत्रापि ह्रस्वः प्राप्नोति खलु तत् कथं वार्यते गोस्त्रियोरुपसर्जनस्य इति सूत्रस्य प्रसङ्गः अत्रापि अस्ति खलु इति चेत् उच्यते अस्ति च अत्र गोशब्दस्य स्त्रीप्रत्ययस्य च उपसर्जनता कुतो न ह्रस्वः इति प्रश्नः अतः अत्र तदन्तविधिः सम्यक् करणीया भवति तदन्तविधिः कथं गतमस्ति कथमस्ति इति पश्यामः उपसर्जनं यत् गोपदम् उपसर्जनम् उपसर्जनस्य इति गोशब्दस्य विशेषणम् इत्युक्तम् एवं वा उपसर्जनस्य गो गोः इत्युक्तम् इत्युक्ते उपसर्जनं यद् गोपदम् अस्य तदन्तं यत् प्रातिपदिकं प्रातिपदिकस्य इत्यपि अनुवर्तते खलु तस्य ह्रस्वो भवति इति वक्तव्यम् इदानीं गोः कुलम् इत्यत्र गोपदं किमस्ति उपसर्जनमस्ति एवं वा गोः कुलम् इति गोकुलं गोकुलम् इत्यत्र गोपदं यद्यपि उपसर्जनं परन्तु तदन्तं प्रातिपदिकम् अस्ति वा गोकुलम् इत्यत्र गोशब्दान्तं प्रातिपदिकम् इति अस्ति वा न कुलं कुलम् इति पदम् अन्ते अस्ति कुलपदम् अन्ते अस्ति गोपदम् अन्ते नास्ति एवं वा उपसर्जनं यत् गोपदं तदन्तं यत् प्रातिपदिकम् एवमर्थः करणीयः उपसर्जनं यत् गोपदं तदन्तं प्रातिपदिकम् इदं सम्पूर्णं प्रातिपदिकं गो अन्तं स्यात् तदा भवति ह्रस्वः अत्र गोपदम् उपसर्जनम् अस्ति परन्तु तदन्तं प्रातिपदिकं नास्ति अतः गोशब्दान्तस्य प्रातिपदिकस्य ह्रस्वो भवति इति वक्तव्यम् अत्र गोशब्दान्तं प्रातिपदिकं नास्ति अतः यद्यपि गोपदम् उपसर्जनमस्ति परन्तु तदन्तं प्रातिपदिकं नास्ति इति कारणेन गोकुलम् इत्यत्र तस्य विधानं न भवति अवगतं वा एवमेव स्त्री इति पदमस्ति अत्र स्त्री इति पदेन स्त्र्यधिकारोक्ताः प्रत्ययाः गृह्यन्ते इति उक्तं स्वरितत्वात् इति तेन प्रत्ययग्रहणपरिभाषया प्रत्ययग्रहणपरिभाषा नाम प्रत्ययो गृह्यते यस्मात् सविहितः तदादेः तदन्तस्य च ग्रहणं भवति इति एका परिभाषा वर्तते स्त्री इत्युक्ते स्त्रीप्रत्ययः यस्मात् प्रकृतेः अथवा यस्मात् सविहितः प्रत्ययः तदादेः तदन्तस्य च स्त्रीप्रत्ययस्य प्रकृतिः स्त्रीप्रत्ययान्तं पदं तस्य ग्रहणं भवति इति उच्यते तस्य स्त्रीशब्देन प्रत्ययः इति वचनात् स्त्रीप्रत्ययान्तं पदं स्त्रीप्रत्ययान्तं यत् उपसर्जनम् इति वक्तव्यम् उपसर्जनम् इति अस्य विशेषणम् इत्युक्ते उपसर्जनस्त्रीप्रत्ययान्तम् इति भवति उपसर्जनस्त्रीप्रत्ययान्तं पुनः प्रातिपदिकस्य इति पुनः अत्रापि विशेषणस्य योजनं प्रातिपदिकस्य इति योजनेन उपसर्जनस्त्रीप्रत्ययान्तस्य प्रातिपदिकविशेषणे सति पुनः तदन्तविधिर्भवति तेन उपसर्जनस्त्रीप्रत्ययान्तान्तं यत् प्रातिपदिकम् इति भवति उपसर्जनस्त्रीप्रत्ययान्तं तदन्तं यत् प्रातिपदिकम् इत्युक्ते उपसर्जनस्त्रीप्रत्ययान्तान्तम् इत्यर्थः
इदानीम् अत्र पश्यन्तु, एतेन राजकुमारी इति स्त्री प्रत्ययान्तम् अस्ति वा? राजकुमारी इत्यत्र स्त्री प्रत्ययान्तम्, परन्तु तदन्तान्तम् अस्ति वा? राजकुमारी पुत्रः इत्यत्र राजकुमारी इति स्त्री प्रत्ययान्तान्तम् प्रातिपदिकम् इति अस्ति वा? अत्र तु पुत्रान्तं प्रातिपदिकं, न तु स्त्रीप्रत्ययान्तं प्रातिपदिकम्। इदं प्रातिपदिकं किमन्तमस्ति इति चेत् पुत्रान्तम् अस्ति, पुत्रान्तं प्रातिपदिकं, न तु स्त्रीप्रत्ययान्तम्। महोदये तदन्तम् विशेषणं तदन्तस्य ग्रहणं, विशेषणे येन विधिः तदन्तस्य इति। येन विधि स्तंत जहां भी हम विशेषण का योजन करते हैं तो वहां वो विशेषण उस शब्द स्वरूप का अंत में होना चाहिए। तो एवं च विशेषणमस्ति स्त्री प्रत्ययान्तम् इति, विशेषण प्रातिपदिकम् इति तस्य विशेषण योजनेन प्रातिपदिकान्तम् किं स्यात्? उपसर्जन स्त्री प्रत्ययान्तम् प्रातिपदिकान् प्रातिपदिकस्य अन्ते स्यात्। उपसर्जन स्त्री प्रत्ययान्तम् अस्ति परन्तु तत् प्रातिपदिकं यदस्ति राजकुमारी पुत्रः इति प्रातिपदिकं तत्र अन्ते नास्ति। एवं वा? अतः अत्र अतिप्रसङ्गः न भवति। राजकुमारी पुत्रः इत्यत्र उपसर्जन स्त्री प्रत्ययान्तान्तं प्रातिपदिकं नास्ति, अपि तु अत्र पुत्रान्तं प्रातिपदिकम्, अतः अत्र अतिप्रसङ्गः नास्ति। अवगतं वा? इदानीम् एतत् सर्वं मनसि निधाय वृत्तिं वर्तयति। कथमिति? उपसर्जनगोशब्दान्तस्य उपसर्जनस्त्रीप्रत्ययान्तान्तस्य च प्रातिपदिकस्य ह्रस्वो भवति इति। अवगतं वा? एकं निमिषम्। अस्तु, एवं च उपसर्जनगोशब्दान्तस्य प्रातिपदिकस्य उपसर्जनस्त्रीप्रत्ययान्तान्तस्य च प्रातिपदिकस्य ह्रस्वो भवति। एतेन गोकुलं गोकुलं, राजकुमार्याः पुत्रः राजकुमारी पुत्रः इत्यत्र अतिप्रसङ्गः वारितः भवति। उदाहरणानि किम् इति चेत्, उपसर्जनगोशब्दान्तस्य एकम् उदाहरणं चित्रगुः शबलगुः इति। चित्रगुः अत्र उपसर्जनता अस्ति वा गोशब्दस्य? चित्राः गावः यस्य, सः चित्रगुः। अत्र चित्रगो इति पदं प्रातिपदिकं, गोशब्दान्तं प्रातिपदिकम् अस्ति, इदम् उपसर्जनमपि अस्ति। उपसर्जनं नाम अत्र गौणः इति। उपसर्जनमपि अस्ति, गोशब्दान्तमपि अस्ति, अस्य ह्रस्वो भवति चित्रगुः। एवं शबलगुः। अवगतं वा? इदानीम् उपसर्जनस्त्रीप्रत्ययान्तस्य एकम् उदाहरणं प्रत्ययान्तान्तस्य, निष्कौशाम्भिः अतिखट्वः अतिमालः। निष्क्रान्तः कौशाम्ब्याः इति निष्कौशाम्भिः, निरादयः क्रान्ताद्यर्थे पञ्चम्याः इत्युक्तमस्ति खलु, एतद् वार्तकं तत्र उपरि पठितम् अस्माभिः, कुत्र स्मर्यते वा? एकविभक्ति चापूर्वनिपाते, एकविभक्ति चापूर्वनिपाते इति सूत्रे इदं वार्तिकम् आगतमासीत्, निष्कौशाम्भिः। निष्कौशाम्भिः इत्यत्र कौशाम्बिपदं तावत् उपसर्जनसंज्ञकम् अस्ति।
निष्क्रांतः कौशाम्ब्याः इति निष्कौशाम्बी इति प्राप्नोति तत्र ह्रस्वः भवति निष्कौशाम्बी इति प्राप्ते निष्कौशाम्बिः इति ह्रस्वः विधीयते एवं खट्वाम् अतिक्रान्तः इति अतिखट्वः मालाम् अतिक्रान्तः इति अतिमालः स्त्रीप्रत्ययान्तं प्रातिपदिकमस्ति वा खट्वा इति स्त्रीप्रत्ययान्तं तदन्तं प्रातिपदिकमस्ति वा अतिखट्वा तस्य ह्रस्वः भवति अतिखट्वः एवं माला इति स्त्रीप्रत्ययान्तं प्रातिपदिकं तदन्तम् अतिमाला इति तस्य ह्रस्वः भवति अतिमालः एवम् उपसर्जनगोशब्दान्तस्य चित्रगुः शबलगुः इति उदाहरणम् उपसर्जनस्त्रीप्रत्ययान्तान्तस्य निष्कोशाम्भिः अतिखट्वः अतिमालः इति एतानि उदाहरणानि इदानीम् उपसर्जनस्य इति किं यदि अस्मिन् सूत्रे उपसर्जनस्य इति नास्ति गोस्त्रियोः ह्रस्वो भवति प्रातिपदिकान्ते विद्यमानानां विद्यमानस्य गोशब्दस्य प्रातिपदिकस्य अन्ते विद्यमानस्य स्त्रीप्रत्ययान्तस्य शब्दस्य किं भवति ह्रस्वो भवति इति उच्यते तदा कुत्र अतिप्रसङ्गः स्यात् राजकुमारी इत्यत्र अतिप्रसङ्गः स्यात् अत्र कुमारी इति शब्दस्य उपसर्जनता नास्ति एवं वा राज्ञः कुमारी राजकुमारी अथवा राजकुमारस्य स्त्री राजकुमारी इति इदानीं राजकुमारी इत्यत्र यद्यपि स्त्रीप्रत्ययान्तं प्रातिपदिकं परन्तु उपसर्जनं नास्ति इति कारणेन अत्र ह्रस्वः न भवति यदि अस्मिन् सूत्रे गोस्त्रिजोः इति एतावदेव स्यात् तदा ह्रस्वप्रसङ्गः स्यात् राजकुमारी इत्यत्र स्वरितत्वं किं किमर्थं स्त्रीप्रत्यय स्त्रीप्रत्यय स्त्री अधिकारोक्ताः प्रत्ययाः एव ग्राह्याः इति तत्र स्वरितत्वं किमर्थम् अपेक्षितम् इति यदि कश्चित् पृच्छेत् तं प्रति वदति अतितन्त्रीः अतिलक्ष्मीः अतिश्रीः अत्र तन्त्री इति पदं स्त्रीलिङ्गं परन्तु अत्र ईकारः स्त्रीप्रत्ययः नास्ति एवमेव लक्ष्मी इत्यत्र लक्ष्मी इति पदं स्त्रीलिङ्गं पदं परन्तु अत्र योऽयम् ईकारः श्रूयते लक्ष्मी इति अयम् ईकारः स्त्रीप्रत्ययाधिकारोक्तः न ङीप् ङीष् ङीन् न एवमेव अतिश्रीः इत्यत्रापि यदि स्वरितत्वं न स्यात् उपसर्जनस्त्रीशब्दस्य इत्युक्ते यथा पूर्वसूत्रे पूर्वस्मिन् सूत्रे यथा नपुंसकलिङ्गे विद्यमानं यत् प्रातिपदिकम् इति अर्थः वर्णितः एवमेव स्त्रीलिङ्गे विद्यमानस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति कृत्वा अत्र स्त्रीलिङ्गे अस्ति इति कारणेन इदं प्रातिपदिकं स्त्रीलिङ्गे विद्यते इति कारणेन अत्रापि ईकारस्य ह्रस्वः स्यात् अवगतं वा गोस्त्रियोः उपसर्जनस्य इत्यत्र गोस्त्रियोः इत्यत्र स्त्रीशब्देन स्त्र्यधिकारोक्ताः प्रत्ययाः गृह्यन्ते इति किमर्थमुक्तम् इति चेत् यदि तथा नोच्यते तदा स्त्रीपदेन स्त्र्यर्थः उपलक्षितः स्यात् तेन प्रातिपदिकस्य प्रातिपदिकं यत् स्त्रीलिङ्गे विद्यते तादृशस्य प्रातिपदिकस्य अजन्तस्य किं स्यात् ह्रस्वः स्यात् इति कृत्वा तत्र एषु स्थलेष्वपि अतितन्त्रीः अतिलक्ष्मीः अतिश्रीः इत्यत्रापि ह्रस्वप्रसङ्गः स्यात् स्त्री इति पदेन स्त्र्यधिकारोक्ताः प्रत्ययाः इति वर्णनेन एते ईकाराः अतितन्त्रीः अतिलक्ष्मीः अतिश्रीः इति ईकाराः स्त्रीप्रत्ययस्य अथवा स्त्रीप्रत्यय स्त्री अधिकारोक्ताः प्रत्ययाः न इति कारणेन अत्र ह्रस्वः न भवति अवगतं वा किन्तु तेषां ग्रहणं न भवति अस्तु एकं वार्तिकं पठ्यते अत्र किम् ईयसोः बहुव्रीहेः प्रतिषेधो वक्तव्यः बहुव्रीहौ किं भवति बहुव्रीहेः प्रतिषेधो वक्तव्यः ईयसः बहुश्रेयसि विद्यमानश्रेयसि इति अत्र किमस्ति पश्यन्तु
अतिशयेन प्रशस्या इति विवचन विभज्योपपदे तरबीयसनो इति सूत्रेण तत्र ईयसुन् प्रत्ययः भवति। प्रशस्य शब्दस्य किं भवति, श्र इति आदेशोपि भवति। इयमपि प्रशस्या, इयमपि प्रशस्या, अनयोः मध्ये इयम् अतिशयेन इति श्रेयसि इति उच्यते। श्रेयसी इति पदं, श्रेयसी इति इत्यत्र प्रातिपदिकं किम् आसीत्, प्रशस्य इति आसीत्, प्रशस्य। तस्य प्रशस्यस्य श्रः इति सूत्रेण तत्र प्रशस्यशब्दस्य श्र इति आदेशः भवति। श्रादेशः ईयसुन्, ईयसुन् प्रत्यये परे टी भागस्य लोपः क्रियते। ईयसुन् प्रत्यये परे टेः इति एकं सूत्रम् वर्तते। षष्ठ अष्टाध्यायी वर्तते वा? हा, पुस्तकम् उद्घाटयन्तु। तत्र षष्ठाध्यायस्य चतुर्थपादस्य अन्ते टेः इति एकं सूत्रं वर्तते। तुरिष्टे मे यस्सु टेः इति सूत्रम्। 6-4 दो है ना, 6-4 143 और 6-4 150। दूसरा 155 और एक दो नंबर अदर आगे मुझे 150। हाँ 155, 6 होगा शायद। हाँ जी 6-4 155। हाँ, तुरिष्ठे में यस्सु इस सूत्र से अस्मान सूत्रात इष्ठन इमन इयसुन, इयसुन इयसुः इत्यस्य अनुवृत्तिः वर्तते अत्र। तेः ह्रस्व किं भवति, लोपः भवति इति वर्तते। तं बाधित्वा अत्र प्रकृत्यै काच् इति एकं सूत्रं वर्तते, अग्रे पश्यन्तु। तस्मिन्नेव प्रकरणे टेः इति लोपे प्राप्ते, टेः इति सूत्रेण लोपे प्राप्ते प्रकृत्यै काच् इति एकं सूत्रं वर्तते। लब्धं वा? 163 right. किं भवति, यदि अङ्गम् एकाच् अस्ति तर्हि तत्र प्रकृतिभावः, प्रकृतिभावो नाम लोपाभावः इति, टी भागस्य लोपः न भवति इति उच्यते। अवगतं वा? right. एवं च ईयसन् प्रत्यये परे श्रा इत्यस्य टी भागस्य लोपे प्राप्ते निषेधः क्रियते, प्रकृतिभावः प्रकृतिवद्भावो भवति इति उच्यते प्रकृत्यै काच् इति सूत्रेण। अग्रे किं भवति, श्र ईयसुन् श्रेयस् इति भवति। तस्य असुन् प्रत्ययः उगितस्ति, अतः उगितश्च इति सूत्रेण ङीप् प्रत्ययः भवति। इदानीं श्रेयसि इति पदं, श्रेयसि इति पदम् उगितश्च इति ङीबन्तम्। अवगतं वा? श्रेयसि इति स्त्रीप्रत्ययान्तं पदम्। अस्य बहुशब्देन सह बहुव्रीहिसमासः क्रियते। बह्व्यः श्रेयस्यः यस्य इति बहुश्रेयसी। अत्र कप्रत्ययः प्राप्तः, नद्रिस्य ऊ और नकार दोनों चले जाते हैं। ईयसुन में उकार और नकार दोनों चले जाते हैं, ईयस इतना ही बचता है। ईयसुन प्रत्यय है जिसमें नकार हलंग्यादि सॉरी हलंतम से चला जाएगा, उकार जो है उपदेश योजना ना सके, ईयस बचता है इस प्रत्यय। तो उगित है, yes. उगित प्रत्यय है ये। तो उगित प्रत्ययान्तस्य उगितस्य इति सूत्रेण नीप भवति स्त्रियां। तो श्रेयसी इति पदं स्त्रीलिंगं स्त्री प्रत्ययान्तं च। नद्रतश्च इति उगित में, उगित में आई उन ऊर लृ ये तीन अक्षर ही आता है ना उक में। ऊर लृ, ऊर लृ, यार ये सुन में सकार बचता है तो उगित है ना, उकारित है ना इसमें। ओके, वो उकारित है। ओके ठीक। हाँ, तो नद्रतश्च इति सूत्रेण श्रेयसी पदस्य अथवा बहुश्रेयसी इति पदस्य कप् प्राप्तः, बहुश्रेयसी कः इति प्राप्ते
कपः निषेधो भवति ईयसश्च इति सूत्रम्। ईयसश्च इति सूत्रेण ईयस् प्रत्ययान्तस्य किं भवति बहुव्रीहेः कप् प्रत्ययः न भवति इति उच्यते। एवं च तत्र बहुश्रेयसी इति पदं बहुश्रेयसी इति पदम् अत्र नदी स्त्रीप्रत्ययान्तम् उपसर्जनं सर्वमस्ति ददन्तं प्रातिपदिकं सर्वमस्ति बहुश्रेयसी इति पदं परन्तु अस्य ईकारस्य ईयसुन् प्रत्ययस्य ईकारस्य किं न भवति बहुव्रीहो समासे ह्रस्वः न भवति एवं च बहुश्रेयसी इत्येव भवति न तु बहुश्रेयसी इति। अवगतं वा? इयमपि प्रशस्या इयमपि प्रशस्या अतिशयेन इयं प्रदर्श्या इति कृत्वा श्रेयसी बह्व्यः श्रेयस्यः यस्य सः बहुश्रेयसी कः इति प्राप्ते बहुश्रेयसी इति पदं तत्रापि श्रेयसी इति ईकारस्य ह्रस्वः न भवति यथावत् तिष्ठति बहुश्रेयसी विद्यमानश्रेयसी। अवगतं वा? अगर बहुश्रेयसी में मान लो बहुव्रीहि न होके कर्मधारय होता हाँ तो ह्रस्व हो जाता। इससे आपको समास क्या है ये पता लग जाएगा। बहुश्रेयसी अगर समझ लीजिए परमश्रेयसी इति पदम परमाच इयम श्रेयसी च इति परमश्रेयसी इति भवति न तु परमश्रेयसी। अवगतं वा? तो वहां पर परमश्रेयसी हो जाएगा परमश्रेयसी नहीं होगा। अस्तु एतेन इदं सूत्रं गोस्त्रयोर् उपसर्जनस्य इति सूत्रम् अत्र परिसमाप्तम्। अस्तु अग्रे गोस्त्रयोर् उपसर्जनस्य लुक्तद्धितलुकि लुक्तद्धितलुकि लुक् भवति इति उच्यते। प्रत्ययदर्शनस्य लुक्ष्टु लुपः इति संज्ञाः उक्तः प्रत्ययदर्शनस्य एवं वा प्रत्ययस्य लुक्ष्टु लुपः इति तेषु लुक् इत्यस्य अत्र विधानं क्रियते तद्धितलुकि सति लुक् भवति इति। लुक् प्रथमाविभक्तिः एकवचनं तद्धितलुकि इति सप्तमविभक्तिः एकवचनं अनुवृत्तिः उपसर्जनस्य इति अन्यत् गोस्त्रयोः इति पदम् अनुवर्तते परन्तु अत्र स्त्रीशब्दस्यैव सम्बन्धः गोशब्दस्य सम्बन्धः नास्ति अथवा गोस्त्रयोः इति शब्दात् एकदेशः अनुवर्तते एकदेशानुवृत्तिः क्रियते स्त्रियः इति। का वृत्तिः इदानीं स्त्रीग्रहणम् अनुवर्तते उपसर्जनस्य इति च पूर्वेण ह्रस्वे प्राप्ते लुग्विधीयते स्त्रीप्रत्ययस्य लुगेव भवति इति उच्यते। कदा लुग् भवति उपसर्जनम् इति स्त्रीप्रत्ययान्तं पदम् अस्ति तस्य लुग् भवति कदा भवति यदा तद्धितप्रत्ययस्य लुग् भवति तदा भवति तद्धितलुकि सति स्त्रीप्रत्ययस्य उपसर्जनस्य लुग् भवति इति उच्यते तद्धितलुकि सति अत्र सति इति किं द्योतयति वृत्तिकारः तद्धितलुकि इति सप्तम्यन्तं यदस्ति तत् परसप्तमी नास्ति अपि तु सतिसप्तमी यस्य च भावेन भावलक्षणं। किमर्थं परसप्तमी न अङ्गीक्रियते इति चेत् लुक् इति अभावपदार्थस्य संज्ञा एवं वा लुक् इति कश्चन पदार्थः नास्ति अदर्शनम् इत्युक्ते प्रत्ययस्य अप्रयोगः यत् क्रियते तस्य अभावरूपपदार्थस्य परता न सम्भवति खलु। जो पदार्थ नहीं है वो जो नहीं है वो पदार्थ बगल में है ऐसे कह नहीं सकते ना।
अतः अभावरूप पदार्थस्य परत्वं न संभवति इति कारणेन अत्र तद्धितलुकि इति सप्तम्याः परसप्तमीत्वं न अंगीकृत्य अपि तु सति सप्तमी इति व्याख्यां करोति तद्धितलुकि सति यत् स्त्री प्रत्ययस्य यत् स्त्री प्रत्ययं भवति उपसर्जनं तस्य लुक् भवति इति उच्यते तद्धितलुकि सति स्त्री प्रत्ययस्य उपसर्जनस्य लुक् भवति उदाहरणं पञ्चेन्द्राण्यः देवता अस्य इति पञ्चेन्द्रः दशेन्द्रः पञ्चभिः शष्कुलीभिः क्रीतः पञ्चशष्कुलिः आमलक्याः फलम् आमलकं बदरकं कुवलकम् इति एकैकशः पश्यामः पञ्चेन्द्रः इति एकं पदं पञ्चेन्द्रः कथं भवति इन्द्रस्य स्त्री अथवा इन्द्रस्य पत्नी इति इन्द्राणी इन्द्राणी कथं भवति अष्टाध्यायी वर्तते वा कृपया तत्र चतुर्थाध्यायस्य प्रथमपादस्य इन्द्रवरुणभवशर्वर्द्वमृडहिमारण्ययवयवनमातुलाचार्याणामानुक् इति सूत्रम् उद्घाटयन् प्रायेण पुष्टिमध्ये प्रथमपादस्य पञ्चाशत् तत्र ङीष् इति अनुवर्तते एवं वा तत्रैव ङीष् इति अनुवर्तते प्रायेण अत्र अन्यतो ङीष् इति सूत्रं स्यात् तस्मात् ङीष् इति अनुवर्तते इन्द्र वरुण भव शर्व रुद्र मृड हिम अरण्य यव यवन मातुल आचार्याणां किं भवति ङीष् प्रत्ययो भवति स्त्रियाम् एवमेव आनुक् इति आगमोऽपि भवति इन्द्र प्लस् आनुक् प्लस् ङी इन्द्राणि इति सूत्रम् आनुगागमः एतेषाम् इन्द्रादीनां शब्दानाम् आनुक् इति आगमः इन्द्रानुक् तदनन्तरं ङीष् इति प्रत्ययः एतेन इन्द्राणि इति पदम् इन्द्रस्य स्त्री इति इन्द्राणि आचार्यस्य स्त्री आचार्याणि वरुणस्य स्त्री वरुणानि भवानि शर्वाणि रुद्राणि मृडानि एवम् इदानीम् इन्द्राणि इति पदं पञ्च इन्द्राण्यः देवता अस्य इति तस्मिन्नेव चतुर्थे अध्याये द्वितीयपादे एकं सूत्रमस्ति पश्यन्तु आदौ एव अनतिदूरे सास्य देवता इति एकं सूत्रं लब्धं वा विंशत्युत्तरं 24 सा अस्य देवता अस्य सा देवता इति कृत्वा तत्र प्रत्ययाः विधीयन्ते पञ्च इन्द्राण्यः अस्य देवता पञ्चेन्द्राण्यः देवता अस्य अस्य मन्त्रस्य पञ्चेन्द्राण्यः देवता इति पञ्चेन्द्रो मन्त्रः इति उच्यते इदानीं पञ्च इन्द्राण्यः देवता अस्य अत्र कः समासः बहुव्रीहि न सास्य देवता इति तद्धितसूत्रं खलु तद्धितार्थे किं भवति तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण तद्धितार्थे द्विगसमासः क्रियते अग्रे तद्धितप्रत्ययः देवता अस्य शास्त्रदेवता इति सूत्रेण अग्रे तद्धितप्रत्ययः भविष्यति इति सम्भावनायां किं भवति पञ्च अन्यत् इन्द्राणि अनयोर्मध्ये समासः भवति पञ्च इन्द्राणि अण् शास्त्रदेवता इति अण् अस्य द्विगुसंज्ञा अस्ति वा पञ्चेन्द्राणि इत्यस्य सङ्ख्यापूर्वो द्विगुः इति hmm.
चतुर्थाध्यायस्य प्रथमपादे एकं सूत्रमस्ति तत्र समर्थानां प्रथमाद्वा इति सूत्रस्य सूत्रादग्रे तस्मिन्नेव प्रकरणे इदं सूत्रं द्विगोर्लुगनपत्ये इति सूत्रम् समर्थानां प्रथमाद्वा प्राग्दिव्यतोन् अशुपत्यादिभ्यश्च दित्यदित्यादित्यपत्युत्तरपदान्यः उत्सादिभ्यं त्रिपुंसाभ्यां नैस्तनयो भवनात् तदनन्तरं द्विगोर्लुगनपत्ये तत्र दीव्यति शब्दात् प्राक् प्राग्दीव्यतः तेन दीव्यति खनति जयति जितम् इति एकं सूत्रं चतुर्थपादे अस्ति चतुर्थाध्यायस्य चतुर्थपादे अस्ति तस्मात् पूर्वं द्विगोः ये प्रत्ययाः विधीयन्ते द्विगुसंज्ञकात् प्रातिपदिकात् ये प्रत्ययाः विधीयन्ते तेषां लुक् भवति यदि स प्रत्ययः अपत्यार्थकश्चेत् तर्हि न यदि अपत्याद् भिन्नार्थकः अपत्यार्थात् भिन्नार्थकः प्रत्ययः यदि अस्ति तर्हि तस्य लुक् भवति इति उच्यते द्विगोः लुक् अनपत्ये अत्र तु अपत्यार्थकः अण् वा अत्र अण् पञ्चेन्द्राणि प्लस् अण् अयम् अण् प्रत्ययः कस्मिन् अर्थे आगतः सास्य देवता इस सूत्र के द्वारा सा अस्य देवता इति कृत्वा अत्र अण् प्रत्ययः विधीयते न तु अपत्यार्थे एवं वा अतः अनपत्ये वर्तते वा अण् द्विगोः विहितः वा आम् इदानीं द्विगुशब्दान्तात् विहितस्य अणः अनपत्ये विहितस्य अणः किं भवति द्विगोर्लुगनपत्ये इति सूत्रेण लुग् भवति इदानीं पञ्चेन्द्राणि अण् नास्ति पञ्चेन्द्राणि इति पदं पञ्चेन्द्राणि इति शब्दः इदानीं देवतावाचि अस्ति एवं वा सा अस्य देवता इति अतः इन्द्राणि शब्दवर्ति ङीष् प्रत्ययः उपसर्जनप्रत्ययः इदानीं गौणम् अर्थं वक्ति न तु प्रधानभूतः एवं वा तस्य उपसर्जनस्त्रीप्रत्ययान्तस्य तद्धितलुकि सति अण्प्रत्ययस्य अण्प्रत्यये लुकि सति ङीषः अपि लुग् भवति स्त्रीप्रत्ययस्य अपि लुग् भवति स्त्रीप्रत्ययस्य लुग् भवति इति चेत् स्त्रीप्रत्ययसहचरितस्य आनुगागमस्यापि लुग् भवति ङीषा सह विहितः आनुक् सः अपि गच्छति ङीषे अपगते सोऽपि गच्छति आनुगपि गच्छति इत्युक्ते पञ्च इन्द्रः इति स्थीयते न तु पञ्चेन्द्राणि अवगतं वा पञ्चेन्द्राणि पञ्च इन्द्राण्यः देवता अस्य शास्त्रदेवता इति सूत्रेण यदा तद्धितार्थे द्विगुः क्रियते तस्य तद्धितस्य द्विगोः विहितस्य लुग् भवति द्विगोर्लुगनपत्ये इति तस्मिन् लुकि सति तद्धितस्य लुकि सति स्त्रीप्रत्ययस्यापि लुग् भवति ङीष्प्रत्ययोपि गच्छति ङीष्प्रत्ययः यदा गच्छति तेन सह विहितः आनुगागमः सोऽपि निवर्तते संनियोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति एकं वाक्यं वर्तते नियमः लौकिकः न्यायः अपि यत् यत्सन्नियोगेन यः विधीयते तस्मिन् अपगते संनियोगेन आशिष्टः यः सोऽपि निवर्तते अवगतं वा ङीषि अपगते आनुगपि अपगच्छति एवं च पञ्चेन्द्रः इति रूपं पञ्चेन्द्रः इदानीं पञ्चशष्कुलिः क्षम्यतां पञ्चशष्कुलः इति अस्ति वा पञ्चशष्कुलः इत्येव हा साधु षष्कुलशब्दात् षष्कुलशब्दः गौरादिषु पठ्यते गौरादिगणः कुत्र षिद् गौरादिभ्यश्च इति एकं सूत्रम् अन्यतोङीष्
अस्य अनन्तरं शिद्गौरादिभ्यश्च ये यत् प्रातिपदिकं शिद् अस्ति एवं च गौरादिषु च यानि प्रातिपदिकानि पठ्यन्ते तेभ्यः स्त्रियां नीष् भवति इति उच्यते। इदानीं शष्कुलशब्दः गौरादिषु पठ्यते अतः तस्मात् स्त्रियां नीष् शष्कुली इति पदम् पञ्चभिः शष्कुलीभिः क्रीतः पञ्चभिः शष्कुलीभिः क्रीतः तेन क्रीतम् इति एकं सूत्रं वर्तते। तेन क्रीतमिति सूत्रं पञ्चमाध्यायस्य प्रथमपादे वर्तते। पश्यन्तु कृपया तत् तेन क्रीतं तेन क्रीतम् इति सूत्रमस्ति एवं च तद्धितार्थे किं भवति अनयोः द्विगुसमासः क्रियते पञ्चशष्कुली इति पदं पञ्चशष्कुली तद्धितप्रत्ययः कः ठक् इति प्रत्ययः आर्हादगोपुच्छसङ्ख्यापरिमाणात् ठक् इति सूत्रमस्ति तस्मात् ठक् प्रत्ययः विधीयते। तत्र एकं सूत्रमस्ति कुत्र अस्मिन्नेव प्रकरणे अध्यर्धपूर्वद्विगोः लुगसंज्ञायाम् इति एकं सूत्रं तेन क्रीतम् इत्यस्मात् पूर्वमस्ति 5128 हा तत्र अधिपूर्वात् अर्धपूर्वात् द्विगुपूर्वात् किं भवति द्विगोः विहितस्य अर्हीयप्रत्ययस्य लुग् भवति इति उच्यते। अत्र आर्हीयप्रत्ययः क्रीतार्थविहितः प्रत्ययः आर्हीयो नाम अस्मिन्नेव प्रकरणे पञ्चमाध्याये प्रथमपादे तदर्हति इति एकं सूत्रमस्ति पश्यन्तु अग्रे 60 इत्यस्य अनन्तरं 60तमात् अग्रे तदर्हं क्षम्यतां तदर्हति इति सूत्रम् 5163 हा तदर्हति इति अर्हशब्दः अस्ति वा तस्मात् पूर्वं यद्यत् सूत्रमस्ति तत्सर्वम् अथवा यानि प्रत्ययाः ये प्रत्ययाः सन्ति तेषां सर्वेषाम् आर्हीयप्रत्ययाः इति उच्यते तेषाम् आर्हीयप्रत्ययाणाम् एकतमः क्रीतार्थे विहितः ठक् तस्य द्विगोः विहितस्य आर्हीयप्रत्ययस्य लुग् भवति इति उच्यते। इदानीं पञ्चशष्कुलीभिः क्रीतः पञ्चशष्कुलीकः इति न भवति अपि तु किं भवति पञ्चशष्कुलः इति भवति। अत्र ठक् प्रत्ययस्य लुक् भवति ठक् प्रत्ययस्य लुकि सति लुक्तद्धितलुकि इति स्त्रीप्रत्ययस्यापि लुक् भवति स्त्रीप्रत्ययः स्त्रीप्रत्ययस्य लुकि सति किं रूपं पञ्चशष्कुल पञ्चशष्कुलः इति रूपम् अवगतं वा पञ्चशष्कुलीभिः क्रीतः पञ्चशष्कुलः यदि क्रीतं नपुंसकमस्ति तर्हि पञ्चशष्कुलम् इति भवति पञ्चभिः शष्कुलीभिः क्रीतं पदार्थः क्रीतः पदार्थः यदि नपुंसकलिङ्गान्तः तर्हि पञ्चशष्कुलम् इति भवति पुल्लिङ्गे पञ्चशष्कुलः अवगतं वा पञ्चशष्कुलः एवम् आमलकम् आमलकशब्दात् शिद्गौरादिभ्यश्च इति ङीष्ट आमलकशब्दः अपि आमलक बदरक अन्यत् किम् उक्तमत्र आमलकं बदरकं 4141 शिद्गौरादिभ्यश्च एतेन सूत्रेण तत्र ङीष् प्रत्ययः विधीयते। आमलक्याः फलम् अथवा तस्य विकारः इति एकं सूत्रं वर्तते कुत्र अस्ति इदं सूत्रम् इत्येकं सूत्रं 43134 हा तस्य विकारः इत्यत्र अग्रे मयड्वैतयोर्भाषा न मयड्वैत नित्यं वृद्धशरादिभ्यः इति एकं सूत्रम् नित्यं वृद्धशरादिभ्यः आमलकीशब्दम् आमलकी इति पदमस्ति तत्
वृद्ध प्रातिपदिक अस्ति वा आ इति आदो अस्ति अस्ति वा 43144 नित्यं वृद्धजरादिभ्यः इति सूत्रात् किं भवति मयट् प्रत्ययः भवति आमलकी शब्दस्तावत् वृद्ध प्रत्यय वृद्ध प्रातिपदिकम् अतः वृद्ध वृद्धसंज्ञकात् प्रातिपदिकात् मयट् प्रत्ययः नित्यं भवति आमलकीमयम् इति प्राप्ते आमलकीमयट् इति प्राप्ते तस्य फले लुक् इति सूत्रमस्ति तस्मिन्नेव पादे चतुर्थाध्यायस्य तृतीयपादस्य अन्ते एकं सूत्रं फले लुक् इति सूत्रं 3163 फले लुक् किमुच्यते विकारादिषु अर्थेषु यदि फलं विकारार्थः वृक्षस्य विकारः पत्रम् अथवा अवयवम् इति भवति खलु तत्र यदि विकारार्थे यदि फलं विवक्षितं तर्हि तत्र फले विहितस्य प्रत्ययस्य किं भवति तद्धितप्रत्ययस्य लुक् भवति इति उच्यते आमलक्याः फलम् इति आमलकीमयम् इति न भवति मयट् प्रत्ययस्य लुक् भवति आमलकी इत्येव इदानीम् अवशिष्यते तस्य लुक् तद्धितलुक् इति सूत्रेण स्त्रीप्रत्ययस्यापि लुक् भवति आमलक्याः फलम् आमलकम् इति भवति अवगतं वा एवमेव आम्रवृक्षः अस्ति मतलब तस्य विकारः से मयट् हुआ और उसके बाद नित्यं वृद्ध वाले सूत्र से मयट् का लोप हो गया नहीं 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 उल्टा तस्य विकारः सूत्र अधिक उस अधिकार में नित्यं वृद्ध शरादिभ्यः इस सूत्र से मयट् हुआ राइट उसका फले लुक् से लुक् हो गया ओके ऐसे एक दूसरा उदाहरण देखें तो आम्र शब्द है आम्रवृक्षस्य फलम् आम्रस्य फलम् इति आम्रमयं स्यात् एवं वा परन्तु मयट् प्रत्ययस्य फले अर्थे लुक् भवति तो आम्रवृक्षस्य फलं तदपि आम्रम् इति भवति एवं वा आम्रम् इत्युक्ते आम्रफलम् इत्यर्थः इदम् आम्रम् इत्युक्ते इदम् आम्रवृक्षस्य फलम् इत्यर्थः अस्तु प्रत्युदाहरणानि कंससूत्रस्य लुक् हुआ तद्धित मयट् मयट् आम्रम् मयट् प्रत्यय आया था नित्यं वृद्धचरादिभ्यः आम्र शब्द में आकार जो है वो वृद्धि संज्ञक है तो पूरा प्रातिपदिक वृद्ध प्रातिपदिक हो गया तो नित्यं वृद्धशरादिभ्यः सूत्र से मयट् प्रत्यय का विधान हुआ था उसका हमने फले लुक से लोप कर लुक कर दिया दर्शन कर दिया उसमें स्त्री प्रत्यय था क्या आम्र स्त्री प्रत्यय नहीं था सिर्फ फले लुक का उदाहरण दिया रहा ओके ये तो है आम्र इति पदम आम्र वृक्षः इति अस्ति आम्रः ये पुल्लिंगांत पद है इधर तो स्त्री प्रत्यय नहीं है इधर उपसर्जन प्रत्युदाहरण अस्तु तद्धित ग्रहणं किम् यदि लुक् तद्धित लुकि इत्यत्र तद्धित ग्रहणं नास्ति लुकि सति स्त्री प्रत्ययस्य अपि लुक् भवति इति अयं सूत्रार्थः स्यात् तदा गर्ग्याः कुलं सोरि क्षम्यताम् अत्र गार्ग्याः कुलम् इति स्यात् टङ्कणदोषः जातः गार्ग्याः कुलं गार्गीकुलम् इति एकम् उदाहरणं गार्गीकुलम् इत्यत्र किम् अस्ति गार्ग्याः कुलम् इति विग्रहवाक्यं तस्य कस्य लुक् जातः अत्र गार्ग्याः कुलम् इत्यत्र नस् इत्यस्य एवं वा तद्धितस्य लुक् न जातः अत्र तु सुपोधातुप्रातिपदिकयोः इति सुपः लुक् जातः
केवलम अत्र लुकि सति स्त्री प्रत्ययस्यापि लुक् भवति इति तद्धितग्रहणं नास्ति चेत् तर्हि लुकि सति स्त्री प्रत्ययस्य लुक् स्यात् इति कृत्वा उपसर्जनस्य स्त्री प्रत्ययस्य लुक् स्यात् इति कृत्वा अत्र गार्गी शब्दस्य प्रथमा निर्दिष्टम् इत्यनेन सूत्रेण इति सूत्रेण उपसर्जनसंज्ञा अस्ति उभयगतिरिह शास्त्रे अङ्गीकृतः लौकिकस्य स्त्री प्रत्ययस्य ग्रहणमपि लौकिकस्य गौणार्थकस्यापि ग्रहणं शास्त्रीयस्य इत्युक्ते प्रथमा निर्दिष्टं समास उपसर्जनम् इति उभयोः अत्र ग्रहणमस्ति गार्ग्याः कुलम् इत्यत्र इदम् उपसर्जनं यदस्ति गार्गी इति पदं तत् प्रथमा निर्दिष्टं समास उपसर्जनम् इति सूत्रेण उपसर्जनसञ्चकमपि अस्ति एवमेव लुगपि जातः स्त्रीप्रत्ययान्तोपि वर्तते शब्दः तस्य किं स्यात् स्त्रीप्रत्ययस्य लुक् स्यात् एवं वा यदि अस्मिन् सूत्रे तद्धितम् इति पदं नास्ति लुक् तद्धितलुकि इत्यत्र लुक् लुकि इति सूत्रं स्यात् लुग् लुकि इति लुग् लुकि इति सूत्रे किं स्यात् यदि लुग् भवति तदा प्रत्यय स्त्रीप्रत्ययान्त उपसर्जनस्त्रीप्रत्ययान्तस्यापि लुग् भवति उपसर्जनस्त्रीप्रत्ययस्यापि लुग् भवति इति कृत्वा तत्र सर्वत्र अत्रापि लुक् प्रसङ्गः स्यात् स्त्रीप्रत्ययस्य इदानीं तथा न भवति गार्गीकुलम् इत्येव तिष्ठति अवगतं वा अग्रे लुकि इति किं यदि अस्मिन् सूत्रे लुकि इति नास्ति उपसर्जनस्त्रीप्रत्ययस्य लुक् भवति इति एतावदेव उच्यते तदा बहुत्र अपि प्रसङ्गः गार्गीत्वम् इति अस्ति गार्गीत्वम् इत्यत्र गार्गी इति पदम् उपसर्जनम् अस्ति किमर्थम् उपसर्जनमिदम् गार्गीति पदम् इदानीं प्रधानस्त्री स्त्रीत्वं न बोधयति अपि तु भावार्थं वक्ति एवं वा भावार्थकस्य प्रत्ययस्य विधानात् गार्गी इत्यत्र स्त्रीत्वं प्रधानं नास्ति एवं वा गार्गीशब्दस्य लौकिकम् उपसर्जनं तु अस्ति अतः अत्र लुक् तद्धितलुकि इति नोच्यते लुकि इति नोच्यते उपसर्जनस्त्रीप्रत्ययान्तस्य लुक् भवति इति उच्यते तदा गार्गीत्वम् इत्यत्रापि लुक् स्यात् एवं वा अथवा एवं स्यात् लुक् तद्धिते इति स्यात् लुक् तद्धिते तद्धिते प्रत्यये परे उपसर्जनस्त्रीप्रत्ययान्तस्य लुक् स्यात् इति सूत्रार्थः स्यात् तद्धितमस्ति परन्तु तद्धितं लुग् नास्ति अत्र एवं वा अस्ति वा एवं तद्धिते प्रत्यये परे उपसर्जनस्त्रीप्रत्ययस्य लुक् स्यात् इति कृत्वा अत्र गार्गीत्वम् इत्यत्र तद्धितप्रत्ययः त्वं तस्य तस्मिन् परतः तर्हि प्रत्ययस्य लुक् प्राप्नोति स्म इदानीं तद्धितप्रत्ययः न अपि तु तद्धितस्य लुक् स्यात् तदा एव स्त्रीप्रत्ययस्य लुक् भवति लुक् तद्धितलुकि इति सूत्रम् अवगतं वा अस्तु उपसर्जनस्य इति किमर्थमुच्यते अस्य अपेक्षा किमर्थम् इति चेत् अवन्ति कुन्ति कुरुः इति उदाहरणानि उक्तानि अवन्ति कुन्ती कुरुः इत्यत्र किं किमस्ति पश्यामः अवन्ति इति पदम् अत्र अवन्तेः गोत्रापत्यं स्त्री अवन्ति इति पदम् अवन्ति इति ह्रस्व इकारान्तं तस्य गोत्रापत्यं स्त्री एवमेव कुन्ती इति पदं कुन्तेः गोत्रापत्यं स्त्री अवन्ती कुन्ती एताभ्यां वृद्धेत् कोसलादादा यङ् इति सूत्रेण यङ् प्रत्ययः विधीयते यङ् एवमेव कुरुशब्दः वर्तते कुरोः गोत्रापत्यं स्त्री इति कुरुनादिभ्योऽण्यः इति एकं सूत्रं तस्मात् अपत्यार्थे ण्य इति प्रत्ययः विधीयते एतेभ्यः विहितयोः यङ् ण्य प्रत्ययोः किं भवति
स्त्रियां अवंति कुंति कुरुभ्यश्च इति सूत्रेण अपत्य प्रत्ययस्य लुग् उच्यते। चतुर्थाध्यायस्य प्रथमपादस्य अन्ते एतानि सूत्राणि उक्तानि सन्ति। 4.1 अन्ते 4.1, 171, 172। हाँ, स्त्रियां अवंति कुंति कुरुभ्यश्च इति सूत्रेण एतेषां अवंति कुंति कुरु एतेषां अपत्यप्रत्ययानां, कीदृशानां अपत्यप्रत्ययानां? स्त्रियां विहितानां। यदि गोत्रापत्यं स्त्री इति अस्ति, यदि गोत्रापत्यं पुमान् तत्र लुग् न भवति, यदि गोत्रापत्यं स्त्री अस्ति तर्हि तस्य अपत्यप्रत्ययस्य लुग् भवति इति उच्यते। इदानीम् अवन्ति कुन्ति शब्दाभ्याम् अग्रे किं भवति? अवन्ति शब्दात् अवन्तिप्रत्ययात् अण् प्रत्ययः विहि अवन्ति शब्दात् अण् प्रत्ययः विहि अथवा क्षम्यतां यङ् प्रत्ययः विहितः, तस्य यङ् प्रत्ययस्य लुग् जातः अवन्ति इति अस्ति इदानीम्। एवमेव कुन्ति इति इकारान्तमस्ति, तस्य इतो मनुष्यजातेः इति सूत्रेण नीष् प्रत्ययः विधीयते, अवन्ती कुन्ती इति रूपम्। इदानीं तद्धितप्रत्ययस्य लुग् जातः, परन्तु अयं स्त्रीप्रत्ययः अस्ति खलु, अवन्ती कुन्ती इत्यत्र ङीष् प्रत्ययः, सः उपसर्जनं नास्ति, सः प्रत्ययः उपसर्जनं नास्ति। एवमेव कुरुशब्दात् ण्यप्रत्ययस्य लुकि सत्यपि, कुरुशब्दात् ऊङ्तः इति एकं सूत्रम्, उकारान्तात् प्रातिपदिकात् ऊङ् इति प्रत्ययो भवति इति उच्यते स्त्रियां, कुरू इति रूपम्। अत्र नीषा ऊङा च तद्धितार्थः गोत्रापत्यं स्त्री प्रधानमेव अभिधीयते। अवन्तिकुन्तिशब्दाभ्यां पुरुषशब्दाच्च किं भवति? प्रत्ययार्थः अपत्यार्थः अन्यत् स्त्री, यत् सर्वं प्रधानमेव अस्ति, अप्रधानं नास्ति, उपसर्जनं नास्ति। अवगतं वा? अतः एतेभ्यः विहितस्य स्त्रीप्रत्ययस्य लुग् न भवति। तद्धितस्य लुकि सत्यपि स्त्रीप्रत्ययान्तस्य स्त्रीप्रत्ययस्य लुग् न भवति, कुतः? उपसर्जनता नास्ति इति कारणेन। अवगतं वा महोदय? स्पष्टमस्ति। एतेन इदमपि सूत्रं परिसमाप्तं, लुक् तद्धित लुकि भवतु वा। अत्र कक्षां परिसमापयामः।